श्रीपुष्पदन्त उवाच महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाचः सर्वस्वमतिपरिणामावधिगृणन् ममापेशस्तोत्रे हरणिरपवादः परिकरः अतीतः पन्थाणं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्य कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वशः मधुस्फीता वाच परममृतं निर्मितवत स्तव ब्रह्मण किं वागपि सुरगुरुर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुणामित्यर्थेऽस्मिन् पुरमथन बुद्धिरव्यवसिता तवैश्वर्यं यत्त जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्याणामस्मिन् वरद रमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमीह किं काय स खलु किमुपाय स्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुस्थो हतधियः कुतरकोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरणादृत्य भवति अणीशो वा कुर्याब्धुवनजननेकपरिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यं योग पशुपतिमतं वैष्णवमिति प्रभिम्ने प्रस्थाने परमिदमदपथ्यमिति च रुचीणां वैचित्र्यादृजकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव मोक्षखट्वाङ्गं परशुरजिणं भस्मफनिनः कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं ददति तु भवद्भ्रो प्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रव्याध्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिर्हेमि त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चोर्हरिरथः परिच्छेतुं यातावनलमणलस्कन्धवपुषः ततो भक्तिश्रद्धाभरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहुन्भृतरनकण्डो परवशान् शिरःपद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फुरजितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदतिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यद्धृद्धिं सुत्राम्नो वरद परमोच्चैरपि सतिम् अधश्चक्रे बाणपरिजनविधेय त्रिभुवनाः न तच्छित्रं तस्मिन् वरिवसितरित्वच्चरणयोर्न कस्याप्युन्नत्ते भवति शिरसस्त्वयवनदेः अकाण्डः ब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्य सिद्ध्यस्त्रिणयनवीशं संव्रतवता सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्नीशत्वामितरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि वशुषुपथ्य परिभवः महीपादाघाताद्व्रजति सहसा संशयपदम् पदं विष्णुर्भ्राम्यद्भुजपरिगरुग्णग्रहगणम् मुहुर्द्योर्द्योऽस्त्यं यात्यनिभृतजटाताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता
वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृशतलघुधृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमीत् जनेन्नैवोण्येयं धृतमहिमदिव्यं तव वपो रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणि शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधेः विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधियाः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेकोणे तस्मिन्निजमुदहरण्येत्रकमलम् गतो भक्त्युद्रेकपरिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागरति जगताम् क्रतो सुप्ते जाग्रत्वमसि फलयोगे क्रतुमताम् क्वकर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वं सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनाः क्रियादक्षो दक्ष क्रतुपतिरधीशस्तनुभृताम् ऋषीणामार्त्विज्यं शरणदसदस्यासुरगणाः क्रतुभ्रेशस्त्वत्त क्रतुफलविधान व्यसनिनो ध्रुवं कर्तु श्रद्धा विदुरमभिचाराय हि मखाः प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरम् गतं रोहिद्भूतामृरमयुषमृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्रा कृतममुम् त्रसन्तं तेद्यापि त्यजति न मृगव्याधरभसाः स्वलावण्याशंसा धृतधनुषमहनाय तृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात् अवैति त्वामद्धा वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाच्या सहचरा चिताभस्मल्लेपस्रगपि नृकरोटि परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलम् तथापि स्मरतॄणां वरद परमं मङ्गलमसि मणप्रत्यक्षित्ते सविधमवधायात्तमरुतः प्रहर्षद्रोमाण प्रमदसलिलोत्सङ्गितदृशाः यदा लोक्याराधं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिणस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहः त्वमापत्स्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम् न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीणपि सुरान् अकाराद्दैर्वण्ये स्त्रिभिरभिदधत्तेर्न विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमनुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोग्रः सह महान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियायास्मे धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमक्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरशिष्ठाय तृणयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वत्पत्तो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः वृषपरिणतिचेतक्लेशवश्यं क्वचेदम् क्व च तव गुणसिंहोल्लङ्घिनी शश्वतृद्धि इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् आसितगिरिसमं स्यात्कजल्लं सिन्धुपात्रे
सुरतरुवरशाखालेखनी पत्रमुरवी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरार्चितस्तेन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठपुष्पदन्ताभिधानो रुचिरमलघो वृत्ते स्तोत्रमेतच्चकार अहरहरणवद्यं दुर्जटये स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तपुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशम् कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौले देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षिद्दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्य प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोपम्यं मनोहारी शिवमीश्वरवर्णनम् इत्यशा वाङ्मयी पूजा श्रीमद्शङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल वेशहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सोप्रीणितो भवति भूतपतिर्महेश श्रीपुष्पदन्तविरचित शिवमहिम्न स्तोत्र।